सोला भागवत विद्यापीठे अस्माकं भारतदेशस्य सप्तसप्ततितमे गणतंत्र दिवसे आयोजितेऽस्मिन् गणतंत्र पर्वणि भारतमातुः चरणयोः पूर्वं प्रणम्य पूज्याः दादाजी वर्याणां चरणयोः प्रणम्य पूज्याः भागवत ऋषयः मुख्यातिथयः सर्वेपि शास्त्र संरक्षकाः गुरवः भारत मातुः सेवारताः बालकाः तथा मे मित्राणि च सर्वेभ्यो नमो नमः। अद्य आयोजिते कार्यक्रमेऽस्मिन् अहं शौनक भद्रेशभाई व्यासः भारतीय संविधानस्य महत्त्वविषये किञ्चित् वच्मि। वयं जानीमः यथा उष्णतायाः अनन्तरं शैत्यस्य अनुभवः आनन्ददायकः भवति, तथैव परदेशीयजनैः अस्माकम् उपरि बहुवर्षपर्यन्तं शासनं कृतं, कष्टं दत्तम्। अतः परतन्त्रतायाः अनन्तरं स्वतन्त्रतायाः प्राप्तिः आनन्ददायिनी एव भवति। वयं सर्वेपि भारतीयसंस्कृतेः संरक्षकाः स्मः, अतः वयं जानीमः यज्ञस्य फलमस्ति स्वर्गप्राप्तिः। अस्मिन् स्वतन्त्रता आन्दोलनात्मके यज्ञेऽपि अनेकैः वीरपुरुषैः स्वप्राणानाम् आहुतिः दत्ता। तस्यैव फलरूपेण 47-उत्तर-90-शततमे वर्षे अस्मभ्यं स्वतन्त्रतारूपी स्वर्गप्राप्तिः जाता। स्वर्गप्राप्तेः अनन्तरं देशस्य सुशासनाय संविधानस्य आवश्यकता आसीत्। संविधानं नाम देशस्य सुशासनव्यवस्थायै रचितानां नियमानां संग्रहः। अस्माकं जीवनमपि अनुशासनं विना अव्यवस्थितं भवति। तर्हि संविधानस्य रचना डॉक्टर बाबासाहेब आम्बेडकरस्य अध्यक्षपदे भारतीय संविधानस्य रचना जाता। संविधान रचनायै वर्षद्वयम् 11 मासाः एवं च 18 दिवसाः सञ्जाताः। तस्य संविधानस्य स्वीकारः 50-उत्तर-19-शततमे वर्षे जातः अस्मिन् दिने। अतः अयं दिवसः गणतन्त्रदिवसरूपेण स्वीक्रियते। अयं दिवसः अस्मभ्यं ज्ञापयति यत् वयं सर्वेपि एकस्य भारतीयपरिवारस्य स्मः। देशस्य शासनं राष्ट्रपतिः करोति, तथैव राज्यस्य शासनं राज्यपालद्वारा भवति। अन्ते एका अस्माकं संविधानस्य विशेषता वर्तते। सर्वेषां देशानां संविधानेभ्यः अस्माकं भारतीय संविधानम् अति विस्तृतमस्ति एवं च लेखनस्वरूपात्मकमस्ति। इयम् अस्माकं संविधानस्य विशेषता वर्तते। अन्ते विष्णुपुराणस्य एकेन श्लोकेन अहं विरमामि वाचा। विष्णुपुराणे भगवान् वेदव्यासः कथयति, गायन्ति देवाः किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। भवद्भिः अहं श्रुतः, तदर्थं भवतां सर्वेषां धन्यवादः।